निराकार ब्रह्मणि तल्लीन भूत्वा निर्विकल्प समाधौ स्थितः स सुखदेवः भगवतः साकार स्वरूपस्य गुणैः आकृष्टः भूत्वा श्रीमद्भागवतस्य ग्रन्थस्य अध्ययनं करोति इति द्वितीयस्य प्रश्नस्य उत्तरं प्राप्य प्रसन्नाः ते शौनकादयः मुनयः पुनः अपरं प्रश्नं पृच्छन्ति। ते मुनयः वदन्ति, हे भगवन्, वयं तु श्रुतवन्तः यदा परे सुखदेवः श्रीमद्भागवतस्य ग्रन्थस्य अध्ययनं कृतवान् तत्पश्चात् सः सुखदेवः भागवतं नृपं परीक्षितं श्रावितवान्। सप्तदिवसपर्यन्तम् एकस्मिन्नेव स्थाने उपविश्य नृपस्य अपवित्रम् अन्नं भुक्त्वा श्रीमद्भागवतस्य कथा श्रावितवान्। अत्र अस्माकं शङ्का जायते, पुनः तस्य परीक्षितः तेन शुकेन सह कुत्र कथं मिलनम् अभवत्? वयं श्रोतुम् इच्छामः, अस्माकं जिज्ञासायाः पूरणं करोतु भगवन् इति ते शौनकादयः मुनयः तं सुतं पृच्छन्ति। प्रसन्नः सुत तान् मुनीन् सम्बोध्य वदति, परीक्षितः, जन्मतः एव अहम् एतं प्रसङ्गं श्रावयामि। परीक्षितः, जन्म कर्म मोक्षपर्यन्तं कथां श्रावयामि। परीक्षितः, जन्मतः एव भगवतः श्रीकृष्णस्य उदयो भवति, यस्य जनस्य जीवनगाथा भगवता सह सम्बद्धा अस्ति, तस्य जनस्य जीवनगाथा भगवत्कथावत् एव भवति। अतः अहं जन्मतः एव परीक्षितः कथा श्रावयामि इति उक्त्वा सः सुत वदति, यदा मृधे कौरवसृञ्जयानां वीरेष्वथो वीरगतिं गतेषु भृकोदराविद्ध गदा विमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे। महाभारतस्य युद्धस्य अन्ते प्रायशः सर्वे वीराः वीरगतिं प्राप्तवन्तः। भीमसेनस्य गदया भग्न उरुदण्डः युक्तः सः दुर्योधनः मरणासन्न भूत्वा रणाङ्गणे पतितः आसीत्। तेन दुर्योधनेन सह मिलनार्थं तस्य मित्रं गुरुपुत्र अश्वत्थामा आगच्छति। अश्वत्थामा तादृशं स्वमित्रं दृष्ट्वा तं दुर्योधनं प्रसादयितुम् इच्छति। अतः स पृच्छति, भो मित्रः, भवतः अन्तिमा इच्छा का अस्ति? भवान् केन कर्मणा प्रसन्न भवति? वदतु, अहं भवतः अन्तिमाम् इच्छां पूरयितुम् इच्छामि। दुर्योधन पञ्चपाण्डवानां विनाशेन एव अहं प्रसन्न भवामि। मम अन्तिमा इच्छा अस्ति पाण्डवानां मृत्युसमाचारं श्रोतुं प्राप्नुयाम् इति। तत्पश्चात् सः अश्वत्थामा स्वस्य मित्रस्य प्रियं कार्यं करोमि इति मत्वा पाण्डवशिबिरं प्रति गच्छति। तस्मिन् दिवसे भगवान् श्रीकृष्णः पञ्चपाण्डवान् स्वीकृत्य कौरवशिबिरे गत्वा शयनं करोति। पाण्डवस्य शिबिरे पाण्डवपुत्राः सुप्ताः आसन्। अज्ञानवशात् सः अश्वत्थामा पाण्डवाः एव अत्र सुप्तवन्तः इति मत्वा तान् पाण्डवपुत्रान् मारयति। तत्पश्चात् दुर्योधनस्य पार्श्वे गत्वा वदति, मित्र, अहं भवतः कार्यं कृतवान्। पञ्चपाण्डवानां मृत्युसमाचारं श्रुत्वा प्रसन्नः दुर्योधनः हर्षितः भवति। वदति, अहं तेषां पञ्चपाण्डवानां छिन्न शिरांसि द्रष्टुम् इच्छामि। तत्पश्चात् अश्वत्थामा निष्कास्य दर्शयति। दुर्योधन पश्यति तु तत्र पाण्डवानां शिरांसि न आसन्, अपि तु पाण्डवपुत्राणां शिरांसि दृष्ट्वा सः दुर्योधन खिन्नमनस्कः भवति, विषादयुक्तः भवति। दुर्योधनः अपि न इच्छति तेषां निर्दोषाणां बालानां मृत्युः भवेत् इति। अतः सः दुःखी भवति। दुर्योधनः शापितः आसीत्, शापं प्राप्तवान् आसीत्। यदा हर्षविषाद एकस्मिन्नेव समये भवति चेत् भवतः मृत्युः भविष्यति। अतः
पाण्डवानां मृत्युसमाचारं श्रुत्वा हर्षितः प्रसन्नः दुर्योधनः पाण्डवपुत्राणां शिरांसि दृष्ट्वा पुनः दुःखयुक्तः दुःखितः भवति, अतः प्राणान् त्यजति। अश्वत्थामा भयभीतः भूत्वा स्वस्य प्राणस्य रक्षार्थं ततः पलायनं करोति। अत्र प्रातःकाले माता द्रौपदी पुत्रान् उत्थापयितुम् आगच्छति, परन्तु पुत्राणां तादृशीम् अवस्थां दृष्ट्वा सा विलपति, रोदनं करोति। पञ्चपाण्डवाः तत्र आगच्छन्ति, भगवान् श्रीकृष्णः च तत्र आगच्छति। अर्जुन तां द्रौपदीं सम्बोधयति, वदति अयि भीरु, अहं भवत्याः अश्रूणि इदानीं न प्रोञ्छयामि। यदा तम् आततायिनम् अश्वत्थामानं पशुवत् बद्ध्वा भवत्याः पुरतः आनयामि, तस्य शिरः शरीरात् भिन्नं कृत्वा तव पुरतः स्थापयामि। तस्य आततायिनः अश्वत्थाम्नः छिन्नमस्तके स्वस्य पादयोः स्थापनं कृत्वा स्वस्य पुत्राणाम् अन्तिमां तिलाञ्जलिं भवती दास्यति, तदा एव भवत्याः अश्रूणि अहं प्रोञ्छयामि इति उक्त्वा भगवन्तं श्रीकृष्णं सारथिं कृत्वा सः अर्जुनः अश्वत्थामानम् अन्वेष्टुं ततः निस्सरति। अश्वत्थामा भयभीतः भवति, स जानाति अर्जुन माम् अन्वेष्टुम् आगच्छन् अस्ति, अतः स्वप्राणस्य रक्षार्थं सर्वत्र विचरति, दशासु दिशासु भ्रमति, कुत्रापि आश्रयं न प्राप्नोति। तत्पश्चात् भयभीतः अश्वत्थामा स्वस्य प्राणान् रक्षार्थं ब्रह्मास्त्रं प्रहरति। ब्रह्मास्त्रं गत्वा अर्जुनं ज्वलयितुम् इच्छति, कष्टं दातुम् इच्छति। अर्जुनः भयभीतो भूत्वा भगवतः श्रीकृष्णस्य शरणे गच्छति। कृष्ण कृष्ण महाबाहो भक्तानां भयङ्कर त्वमेको दह्यमानानां मपवर्गोऽसि संश्रिते। भगवान् श्रीकृष्ण अर्जुनस्य प्रार्थनां स्वीकृत्य श्रुत्वा स्वस्य शरणे आगतम् अर्जुनं रक्षितुं स वदति, अश्वत्थामा स्वस्य प्राणान् रक्षितुं ब्रह्मास्त्रं त्यक्तवान्, अतः अश्वत्थाम्नः ब्रह्मास्त्र अस्ति, भवान् अपि स्वस्य ब्रह्मास्त्रं क्षिपतु। आचम्य ब्रह्मास्त्रं प्रहरतु, उभयो ब्रह्मास्त्रयोः संहारं च करोतु इति भगवान् आदिशति। तत्पश्चात् भगवतः आज्ञानुसारं सः अर्जुनः जलम् आचम्य भगवन्तं प्रणम्य परिक्रम्य च ब्रह्मास्त्रं प्रहरति, उभयोः ब्रह्मास्त्रयोः संहारं च करोति। तत्पश्चात् तं भयभीतम् अश्वत्थामानं पशुवत् बद्ध्वा स्वशिबिरं प्रति गच्छति। मार्गे भगवान् श्रीकृष्ण अर्जुनस्य धर्मस्य परीक्षां नेतुम् इच्छति। अतः स वदति, भो अर्जुनः, एषः आततायी अस्ति, एषः अधार्मिकः जनः अस्ति, मत्तं प्रमत्तं उन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं वीरथं भीतं नरीको हन्ति धर्मवित्, परन्तु एषः अधार्मिकः अस्ति। सुप्तानां बालकानां विनाशं कृतवान्, स्वस्य कृते अपि न। एतस्य कर्मणा एतस्य स्वामी अपि प्रसन्न न अभवत्, अतः एतस्य कृते मृत्युदण्डं दातुम् अर्हति इति भगवान् श्रीकृष्ण अर्जुनस्य धर्मस्य परीक्षां नेतुं वदति। तत्पश्चात् परन्तु सः विशालहृदयः युक्तः अर्जुनः गुरुपुत्रं मारयितुं न इच्छति स्म। पुनः भगवान् वदति, यतोहि भवान् तु द्रौपदी वचनं च दत्तवान्, एतस्य छिन्ने मस्तिष्के पादयोः स्थापनं कृत्वा पुत्राणां तिलाञ्जलिं दास्यति इति भवान् उक्तवान् इति भगवान् मार्गे अर्जुनं प्रति वदति। यदा शिबिरं प्राप्नोति स्वस्य अनुचितेन कर्मणा सह अश्वत्थामा घृणितकर्मणा अत्यन्तः लज्जितः आसीत्। अधः शिरः कृत्वा
स्थितः आसीत्, भयभीतः आसीत्। तादृशम् अश्वत्थामानं दृष्ट्वा द्रौपदी द्रवितहृदययुक्ता भवति। सा वदति, मुच्यतां मुच्यताम्, एषः ब्राह्मणो नितरां गुरु। एषः ब्राह्मणः अस्ति, अस्माकं पूजनीयः अस्ति, माननीयः अस्ति, वन्दनीयः अस्ति। ब्राह्मणानाम् अनुग्रहेण एव, अर्थात् एतस्य पितुः अनुग्रहेण एव भवन्तः शास्त्रज्ञः भूतवन्तः। अतः एतं न पीडयन्तु। मम पुत्राणां विनाशेन अहं यथा दुःखिनी अस्मि, तथैव एतस्य विनाशः भवति चेत् एतस्य माता अपि तथैव दुःखिनी भवति। अतः एतं त्यजतु इति सा द्रौपदी प्रार्थयति। द्रौपद्याः कथने नकुल, सहदेव, अर्जुनः, युधिष्ठिरः सर्वे सहमतः भवन्ति, परन्तु भीमसेनः न मन्यति। स वदति, एषः आततायी अस्ति। सुप्तानां निर्दोषाणां बालानां विनाशं कृतवान्, एतस्य कृते मृत्युदण्ड एव सम्यक् अस्ति इति उक्त्वा स तत्र वदति। अर्जुनः किं कर्तव्य विमूढः भवति, भगवन्तं पश्यति। भगवान् श्रीकृष्ण अर्जुनं पश्यन् वदति, ब्रह्मबन्धुर्न हन्तव्य आततायी वदार्हणः मयैव भयमाम्नातं परिपाह्यानुशासनम्। अर्जुन, ब्राह्मणस्य कृते शास्त्रेषु हत्या वधस्य विधानं नास्ति, पुनः आततायिनं मारितव्यम् एव अस्ति। अतः मम कथनं मन्यतु, अर्थात् मम कथनस्य अभिप्रायं ज्ञात्वा दण्डं ददातु इति वदति। भगवतः अभिप्रायं ज्ञात्वा सः अर्जुनः करवालं निष्कास्य, खड्गं निष्कास्य, तस्य जन्मतः एव सिद्धः ललाटे मणि आसीत्, तं मणिं निष्कासयति। अपमानं कृत्वा, तिरस्कारं कृत्वा, शिबिरात्, स्थानात् तम् अश्वत्थामानं निष्कासयति। विद्वांसः वदन्ति, यज्ञोपवीतं शिखाच्छेदनं च कृत्वा ततः अपमानं कृत्वा, तिरस्कारं कृत्वा निष्कासितवन्तः इति च वदन्ति। तत्पश्चात् तत्र युधिष्ठिरः भ्रातृभिः सह गत्वा पुत्राणाम् अन्त्येष्टिक्रिया सम्पादयति। अत्र अश्वत्थामा पुनः विचारयति, महाभारतस्य युद्धे पूर्वमेव अर्जुनपुत्रस्य अभिमन्योः मृत्युः अभवत्, पुनः द्रौपद्याः पञ्चपुत्राणां च मृत्युः अभवत्। इतः परं पाण्डवस्य वंशस्य विनाशार्थम् अभिमन्युपुत्रः उत्तरायाः गर्भे वर्धितः अस्ति। तस्य बालकस्य विनाशं करोमि चेत् पूर्णरूपेण कौरववंशस्य पाण्डववंशस्य च विनाशः भविष्यति इति विचिन्त्य पुनः स विचारयति, ब्रह्मास्त्रं त्यक्तुम् इच्छति। पञ्चपाण्डवान् लक्षितं कृत्वा ब्रह्मास्त्रं त्यजति, पुनः उत्तरायाः गर्भे स्थितं बालकं लक्षितं कृत्वा अपरं ब्रह्मास्त्रं च क्षिपति। अत्र भगवान् श्रीकृष्ण पश्यति, उत्तरा अत्यन्तं व्यथिता भूत्वा स्वस्य शरणे आगतवती। सा भगवन्तं प्रार्थयति, पाहि पाहि महायोगिं देवदेव जगत्पते, नान्यं त्वदभयं पश्य यत्र मृत्युः परस्परं। भगवान् श्रीकृष्ण पञ्चपाण्डवानां रक्षार्थं सुदर्शनं चक्रं त्यजति। तत्पश्चात् पुनः स्वयं सूक्ष्मस्वरूपं धृत्वा उत्तरायाः गर्भे प्रविशति। गदायाः भ्रमणं कृत्वा, अर्थात् गदा भ्रमयित्वा तस्य बालकस्य रक्षां करोति। पुनः तत्पश्चात् पश्यति, सर्वे सकुशलाः सन्ति, प्रसन्नाः सन्ति, हर्षिताः सन्ति। भगवान् श्रीकृष्ण सर्वं सम्यक् कृतवान्। तत्पश्चात् प्रसन्नाः सर्वे प्रफुल्लतया तत्र निवासं कुर्वन्ति। एकस्मिन् दिवसे भगवान् श्रीकृष्ण द्वारकां गन्तुम् इच्छति।
वदति तदा कुन्ती माता भगवतः श्रीकृष्णस्य स्तुतिं करोति। सा एषः साक्षात् नारायणः अस्ति इति जानाति। तत्पश्चात् भगवतः स्तुति प्रार्थना करोति। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। पुनः विचारयति एषः नारायणः एषः गोविन्दः अस्मान् बहुवारं रक्षितवान्। पुनः सा अत्यन्तः प्रसन्ना माता पुनः भगवन्तं प्रार्थयति, हे भगवन्, भवान् बारं अस्माकं रक्षा कृतवान्, अस्मान् रक्षितवान्। हे भगवन्, कस्मात् स्थानात् भवान् कथं अस्माकं रक्षा कृतवान्? विषान्महाग्ने पुरुषाददर्शनात् दशत्सभाया वनवासकृच्छतः मृधेनेकमहारथास्त्रतो दौड्यस्त्रतश्चास्महरे विरक्षिताः। एतस्मात् परिस्थितात् भवान् अस्मान् रक्षितवान् हे भगवान् इति उक्त्वा सा माता कुन्ती भगवतः श्रीकृष्णस्य स्तुतिं करोति। प्रसन्न भगवान् पश्यति पितृशोषा एषा कुन्ती बाल्यकालतः एव बहूनि दुःखानि प्राप्तवती, कष्टानि सहनं कृतवती। अतः एषा इदानीं जानाति अहं साक्षात् ईश्वरः अस्मि इति। अतः एषा मत् यत्किम् अपि इच्छति किम् अहम् एतस्याः इच्छायाः पूर्णं कर्तुम् इच्छामि इति उक्त्वा भगवान् श्रीकृष्ण वदति, अयि मातः, यदि भवती मत् यत्किमपि इच्छति चेत् याचतु। तदा सा कुन्ती माता प्रसन्ना भूत्वा सा वदति, हे भगवान्, यदि भवान् दातुमेव इच्छति चेत् मह्यं विपदः सन्तु न शाश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्याद् पुनर्भवदर्शनम्। हे भगवान्, यदि भवान् दातुमेव इच्छति चेत् मह्यं विपदः ददातु। यस्यां विपदि अहं भवन्तं स्मरामि, यस्मिन् दुःखे अहं भवन्तं स्मरामि, तर्हि भवतः दर्शनं प्राप्नोमि। भवतः दर्शनं कीदृशम् अस्ति? भवबन्धनतः मोचयति, भवसागरतः मोचयति। अतः यदि दातुमेव ददाति चेत्, दातुमेव इच्छति चेत् मह्यं दुःखं ददातु, कष्टं ददातु, विपद् ददातु हे भगवन् इति माता कुन्ती प्रार्थयति। तत्पश्चात् भगवान् श्रीकृष्ण पाण्डवैः सह हस्तिनापुरे कतिपयानि दिनानि उपविश्य पुनः सः श्रीकृष्ण द्वारकां गन्तुम् इच्छति। इतः परम् अहं द्वारकां गन्तुम् इच्छामि। अत्र सर्वं सम्यक् अस्ति, धर्मपूर्वकं न्यायपूर्वकं भवान् प्रजानां पालनं कुर्वन् अस्ति। सर्वा व्यवस्था समुचिता अभवन्। इतः परं मम सम्पूर्णं कर्तव्यं समाप्तम्। इतः परम् अहं गन्तुम् इच्छामि इति भगवान् श्रीकृष्ण वदति। तदा युधिष्ठिर खिन्नमनस्क भूत्वा भगवतः समीपे गत्वा वदति, हे केशव, अहं स्वस्य जीवने बहूनि पापानि कृतवान्। मम पापकर्मणः फलं मां भोगयितुं धर्मराजः मम कृते अपरं नरकं निर्मापयति चेत् अपि न्यून एव भवति। मम कारणेन एव भीष्मपितामहः इदानीं सरशय्यायां सुप्तः अस्ति। मम कारणेन एव ज्येष्ठस्य पितुः सर्वे पुत्राः विनष्टाः। सैनिकानां गृहे
रोदनमस्ति, अतः अहम् एतादृशं विनाशं कृतवान्, अतः मम पापस्य वर्णनं कर्तुम् अहं न शक्नोमि, गणनां कर्तुम् अहं न शक्नोमि, तस्य प्रायश्चित् कथं करोमि हे केशव। अत्यन्त दुःखी भूत्वा सः युधिष्ठिर भगवतः श्रीकृष्णस्य शरणे आगच्छति। भगवान् तं युधिष्ठिरं सम्बोधयति, परन्तु सः शान्त न भवति। भगवान् श्रीकृष्ण पश्यति स्वस्य अनन्यभक्त भीष्म पितामह स्वस्य मार्गं पश्यन् सोम् आह्वन् अस्ति। भक्तस्य दर्शनार्थं, भक्तस्य इच्छा पूरणार्थं भगवान् श्रीकृष्ण कुरुक्षेत्रं प्रति गन्तुम् इच्छति। अतः पंच पाण्डवान् स्वीकृत्य भगवान् श्रीकृष्ण ऋषिभिः सह कुरुक्षेत्रं प्रति गच्छति। भीष्म पितामह आगच्छन्तं भगवन्तं श्रीकृष्णं पश्यति। मनसा एव तस्य भगवतः श्रीकृष्णस्य स्वागतं करोति, सत्कारं करोति, पूजनोपचारैः तं भगवन्तं प्रसादयति। तत्पश्चात् भगवान् श्रीकृष्ण तस्य पितामहस्य समीपे गत्वा स्वस्य दृष्ट्या स्वस्य करस्पर्शेन तस्य व्यथा निवारयति, पीडा शान्तयति। तत्पश्चात् स वदति, हे तत्त्वज्ञः, हे महाभागः, भवान् एतं युधिष्ठिरम् उपदिशतु। तत्पश्चात् भगवतः आज्ञां स्वीकृत्य सः भीष्म पितामह तं युधिष्ठिरम् उपदिशति। सः भीष्म पितामह राजधर्मान्, दानधर्मान्, मोक्षधर्मान् विभागश, स्त्रीधर्मान्, भगवद्धर्मान् समासव्यसयोगतः, धर्मार्थ काम मोक्षाश्च सहोपायन् यथा मुने, नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित्। सर्वं वर्णयति। तत्पश्चात् तस्य युधिष्ठिरस्य शङ्कायाः निवारणं करोति, जिज्ञासायाः पूर्णं करोति, मनसः मलिनतायाः विनाशं करोति। युधिष्ठिरः स्वस्थः भवति। तत्पश्चात् भीष्म पितामहः पश्यति स्वस्य कर्तव्यम् अहं पूरितवान्, हस्तिनापुरस्य राजसिंहासने योग्यं नृपं स्थापितवान्, इतः परम् अहं प्राणान् त्यक्तुम् इच्छामि इति विचारयति। उत्तरायणस्य आगमनं च अभवत्। तत्पश्चात् भगवन्तं ध्यात्वा, भगवन्तं स्मृत्वा, भगवतः विग्रहं स्वरूपं स्वस्य मनसि निधाय स भगवन्तं स्तौति। भीष्म वदति, इति मतिरुपकल्पिता वितृष्णा भगवति सात्वत पुंगवे विभुम्नि, स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपेयुषि यद्भव प्रवाह। सांसारिकैः विषयैः वितृष्णायुक्ता मम मति भगवती एव अनुरक्ता भवतु इति प्रार्थयति। विविधैः प्रकारैः भगवतः स्तुतिं कृत्वा भगवती एव मनः संलग्नं कृत्वा सः भीष्म पितामहः भगवन्तं पश्यन् प्राणान् त्यजति। गगनतः आकाशतः पुष्पवृष्टि भवति, देवाः जयघोषं कुर्वन्ति, दुन्दुभि इत्यादयः वाद्यवाद्यानि तत्र शब्दं निष्कासयन्ति। तत्पश्चात् पञ्चपाण्डवाः तस्य अन्त्येष्टिक्रियां समाप्य तिलाञ्जलिं जलाञ्जलिं दत्त्वा भगवता सह हस्तिनापुरम् आगच्छन्ति। भगवतः आज्ञया, धृतराष्ट्रस्य आज्ञया च सः युधिष्ठिरः धर्मपूर्वकं न्यायपूर्वकं राज्यं कर्तुम् आरभते। सर्वे प्रजाः प्रसन्नाः आसन्। धर्मराजस्य शासनकाले सर्वत्र
प्रजाः प्रसन्नतया स्वस्य कर्मणि संलग्न भूत्वा स्वस्य जीवनं व्यापयन् आसन्। भगवान् श्रीकृष्ण पश्यति इतः परं मम कर्तव्यं समाप्तम्, इतः परम् अहं द्वारकां गन्तुम् इच्छामि। युधिष्ठिरः अपि भगवतः स्वागतसम्मानार्थं सैनिकैः सह दूरपर्यन्तं भगवन्तं प्रापयितुं गच्छति। अर्जुनः द्वारकां गत्वा भगवन्तं प्रापयति। द्वारकायां भगवतः स्वागतं सत्कारं भवति। तत्पश्चात् अर्जुनः तत्र स्वजनानां कुशलमङ्गलात्मकं समाचारं स्वीकृत्य पुनः हस्तिनापुरम् आगच्छति। अत्र हस्तिनापुरे यदा विदुरः आगच्छति तत्पश्चात् तैः पाण्डवैः सह मिलति, कुशलमङ्गलात्मकं वार्तालापं करोति। तत्पश्चात् पुनः अत्र अभिमन्योः पुत्रस्य परीक्षितः जन्म भवति। सर्वे पाण्डवाः प्रसन्नाः सन्ति। युधिष्ठिरः ब्राह्मणानाम् आह्वानं करोति। ब्राह्मणाः आगच्छन्ति, तत्र तस्य बालकस्य जातकर्मादि संस्काराणि कुर्वन्ति। सर्वे प्रसन्नाः सन्ति। तत्र गोदानः करोति, बहूनि वस्तूनि ददाति, वितरति। सर्वे प्रसन्नाः सन्ति, उत्सव भवति। तत्पश्चात् तत्र ब्राह्मणाः च बहु प्रसन्नाः भवन्ति। सः युधिष्ठिरः तस्य नवजातस्य बालकस्य भविष्यं द्रष्टुम् इच्छति। दैवज्ञाः तत्र आसन्, ते तस्य बालकस्य भविष्यं पश्यन्ति। तत्पश्चात् एषः महाभागवतो महान् भविष्यति इति वदन्ति। तत्पश्चात् तस्य बालकस्य विष्णुरातः परीक्षित् आदि इत्यादि नामकरणं संस्कारं च कुर्वन्ति। तत्पश्चात् एषः दानवीरः भविष्यति, एषः धर्मज्ञः भविष्यति इति तस्य भविष्यवाणी कुर्वन् अन्ते ते दैवज्ञाः वदन्ति एतं बालकं तक्षकः दशति। तक्षकादात्मनो मृत्युं द्विजपुत्रो सपर्जितात् प्रपत्स्यत उपसृत्य मुक्तसङ्गपदं हरे। षष्ठीतमे वर्षे ब्राह्मणशापकारणेन तक्षकदशकेन दशनेन एतस्य बालकस्य मृत्यु भविष्यति। परन्तु चिन्ता मास्तु राजन्, ब्राह्मणः कृपया ब्रह्मज्ञानं प्राप्य एषः बालकः जीवनमुक्त भविष्यति, अर्थात् मुक्त भविष्यति। जन्म मरण रूप संसार चक्रतः एषः बालकः मुक्त भविष्यति, हरेः पदं प्राप्नोति इति वदन्ति। तत्पश्चात् बालकः शीघ्रमेव मृत्युं प्राप्नोति इति श्रुत्वा खिन्नमनस्क युधिष्ठिरः पुनः ब्राह्मणकृपया एव मुक्त भवति इति श्रुत्वा प्रसन्न भवति। इत्थं प्रकारेण ते पाण्डवाः प्रजानां पोषणं कृत्वा तत्रैव वसन्ति। अत्र एकस्मिन् दिवसे विदुरः एकान्ते गत्वा धृतराष्ट्रं गान्धारीं च सम्बोधयति। भयङ्करः समयः आगच्छन् अस्ति, इतः परं स्वस्य आत्मनः कल्याणविषये चिन्तयतु महाराज इति प्रार्थयति। तत्पश्चात् धृतराष्ट्रं गान्धारीं च स्वीकृत्य स विदुर रात्रौ वनं गच्छति। प्रातःकाले युधिष्ठिरः उत्थाय स्वस्य नित्यकर्माणि सम्पाद्य ब्राह्मणानां गुरोः दर्शनं कृत्वा मातापित्रोः दर्शनार्थं पितुः कक्षे आगच्छति। तत्र मातरं पितरं न दृष्ट्वा व्यथिता भवति, भयभीता भवति, प्रार्थयति, कुत्र अस्ति अन्वेषयति, परन्तु न प्राप्नोति, दुःखी भवति। तस्मिन्नेव समये देवर्षि नारद तत्र आगत्य भवतः पिता सुरक्षितः अस्ति, आत्मनः कल्याणार्थं स उपायं चिन्तयन् तत्र वने गत्वा भगवतः हरेः ध्यानं कुर्वन् वसन् अस्ति। शीघ्रमेव स्वस्य कल्याणं करिष्यति। अपरस्य जनस्य विषये चिन्ता न करोतु, स्वस्य विषये चिन्तयतु। इतः परं स्वस्य चिन्ता
करोतु अपरस्य न इति उक्त्वा देवर्षि नारदः भयङ्करः समयः आगच्छन् अस्ति इति सूचयित्वा ततः स्वधाम गच्छति। युधिष्ठिरः भ्रातृभिः सह तत्रैव राज्ये संलग्न आसीत्। एकस्मिन् दिवसे अर्जुनः स्वजनानां समाचारं ज्ञातुं द्वारकां गन्तुमिच्छति। द्वारका गच्छति। अत्र अर्जुनः षड्मासपर्यन्तं हस्तिनापुरं प्रति नागच्छति। अत्र हस्तिनापुरे अपशकुनानि पश्यति। युधिष्ठिरः भ्रात्रा भीमसेनेन सह वार्तालापं करोति। भयङ्करः समयः आगच्छन् अस्ति इव प्रतिभाति भ्राता। पश्यतु अपशकुनानि दृश्यन्ते। अर्जुनः एतावत् समयपर्यन्तं न आगतवान्। द्वारकायां सर्वे सकुशलाः तु भवेयुः इति वदन् आसीत्। तस्मिन्नेव समये अर्जुन तत्र आगच्छति। शोकयुक्तम् अर्जुनं दृष्ट्वा युधिष्ठिरः भयभीतः भवति। बाष्पगद्गदया गिरया स अर्जुनः युधिष्ठिरं पश्यति। यत्किमपि वक्तुम् इच्छति शब्दः न निस्सरन्ति। युधिष्ठिरः पृच्छति, किं भो भ्रातः, भवान् स्वस्य प्रतिज्ञां पूरयितुम् असमर्थः अभवत् किम्? ब्राह्मणानां स्त्रीणां गोः रक्षा कर्तुं भवान् असमर्थः अभवत् किम्? किमर्थम् एतादृशं दृश्यते इति पृच्छति। तत्पश्चात् सः अर्जुन बाष्पगद्गदया गिरया वदति, हे राजन्, वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे परितं तेजो देवविस्मापनं महत्। हे भगवन्, अद्य अहं हरिरूपिणा बन्धुना वञ्चितः अस्मि। अस्माकम् आराध्यदेवः भगवान् श्रीकृष्ण पृथिवीं त्यक्त्वा स्वधाम अगच्छत् इति वदन् तस्य भगवतः सर्वाः कथाः श्रावयति। द्रौपद्याः स्वयंवरे समारोहे अहं यं बलं प्रदर्श्य तां द्रौपदीं प्राप्तवान्। तत् बलं मम नासीत्, तस्य हरेः आसीत्। येन बलेन अहं महाभारतस्य युद्धे तान् महारथीन् जीतवान्। तत् बलं मम नासीत्, तस्य हरेः आसीत्। अद्य अहं तस्य हरेः पत्नीनां रक्षार्थं ताः आनीय आगच्छन् आसम्। मार्गे एकः गोपालः आगत्य ममोपरि विजयं प्राप्य ताः नीत्वा अगच्छत्। अतः अहं तस्य हरेः बलेन एव बलिनः आसम्। अद्य मम बलः रूपी हरि मां त्यक्त्वा अगच्छत् इति वदन् तस्य भगवतः श्रीकृष्णस्य लीलायाः गानं करोति। अत्र युधिष्ठिरः जानाति भगवान् श्रीकृष्ण स्वधाम अगच्छत्। इतः परं वयम् अपि अत्र पृथिवीलोके न वसाम इति विचिन्त्य स्वपौत्राय परीक्षिते राज्यं